ద్వాదశి అండి, కళ్యాణం జరుగుతుంది. ఉసిరికాయ చెట్టుది తులసి దామోదర కళ్యాణం అండి ఇవాళ. रूपाय नमः पूर्वतनवे नमः गौडरूपाय नमः ऋषिकेशाय नमः वामनाय नमः भार्गवाय नमः ओम रामाय नमः आदिन्ये नमः कल्पिने नमः अयानाय नमः विश्वम्भराय नमः आदिदेवाय नमः ओम श्रीधराय नमः ओम कपिलाय नमः ओम ध्रुवाय नमः दत्तात्रेयाय नमः ओम अच्युताय नमः ओम अनन्ताय नमः ओम मुकुन्दाय नमः ओम रतवाहनाय नमः ओम धन्वन्तरे नमः ओम श्रीनिवासाय नमः ओम प्रद्युम्नाय नमः ओम विश्वोत्तमाय नमः ओम श्रीवत्सगोत्रपदराय नमः ओम राजाय नमः अदोषिताय नमः ओम गवाय नमः ओम मोहिनीरूपधराय नमः ओम संयोजनाय नमः ओम ऋतवे नमः ओम जयात्मनाय नमः ओम भूतात्मने नमः अनिरुद्धाय नमः भगवत्सराय नमः नारायणाय नमः गजेन्द्रवराय नमः श्रीरामाय नमः प्रहलादवराय नमः श्रीरविवासाय नमः अग्राय नमः दुर्गमण्डलपतिराय नमः आदिवत्याय नमः भगवते नमः श्रीरप्रियाय नमः नीलतनवे नमः नारायणाय नमः लीलात्मने नमः वादारणाय नमः वागीरथाय जन्मभूपालाय पदाय नमः वपत्नाय नमः लतां प्रभवे नमः राहृतवे नमः विभवे नमः घनश्यामाय नमः जगत्कारणाय नमः प्रियाय नमः रामनाराय नमः सान्दात्मने नमः लीलामानसविग्रहाय नमः दामोदराय नमः विराटरूपाय नमः भूतभव्याभद्रवे नमः दामोदरसूत्रनामे नमः ओम श्री दुर्गाष्टोत्तरशतनामे అక్షంతలు కావాలి మీకు కావాలండి. ओम तुलस्ये नमः ओम पावन्ये नमः ओम पूज्याय नमः ओम वृंदावनानिवासिने नमः ओम ओम पूज्याय नमः ओम वृंदावनानिवासिने नमः ओम ज्ञानदात्रे नमः ओम ज्ञानमये नमः निर्मलाय नमः सर्वपूजिताय नमः सत्याय नमः अपरदेवताय नमः ओम वृंदाय नमः ओम श्रीराममनोत्सवाय नमः ओम कृष्णवर्णाय नमः रोगहस्ते नमः ओम त्रिवर्णाय नमः सर्वकामदाय नमः ओम लक्ष्मीरत्ने नमः अनित्यकृताय नमः ओम सुदत्ते नमः ओम भूमे पावन्ये नमः हरिद्राणे कृष्णाय नमः नमः ओम हरिमाधाकृतालयाय नमः ओम पवित्ररूपिण्ये नमः ओम धन्याय नमः ओम सुगन्धिन्ये नमः अमृतोत्मवाय नमः गुरुपाहरोग्यताय नमः ओम दुष्टाय नमः शक्तित्रयारूपिण्ये नमः देव्ये नमः देवर्षिसंस्कृताय नमः कान्ताय नमः विष्णुमनप्रियाय नमः भूतवेदालभीतज्ञे नमः महापातकनाशिन्ये नमः मनोरथाय नमः वेदाय नमः लोकान्ते नमः विजयोधारिण्ये नमः शङ्खचक्राकथापद्मधारिण्ये नमः कामरूपिण्ये नमः अपवर्तिपदाय नमः रामाय नमः वृषमर्याय नमः सुकेशिन्ये नमः वैकुण्ठवासिन्ये नमः ओम नन्दाय नमः ओम बिम्बोष्टे नमः ओम गोकिलासनाय नमः ओम कपिलाय नमः ओम निम्ननगानः जन्मभूमे नमः ओम आश्वताय नमः मनरूपाय नमः दुःखनाशिन्ये नमः अविकाराय नमः चतुर्भुजाय नमः गरुत्माधानाय नमः कान्ताय नमः कान्ताय नमः विज्ञानिवारिण्ये नमः श्रीविष्णुमानिकाय नमः पुष्टे नमः त्रिवर्धनाय नमः महाशक्ते नमः महामायाय नमः ओम लक्ष्मीवाहने सुपूजिताय नमः सुमङ्गल्यार्चनावेताय नमः सुमङ्गल्यानवर्तन्ये नमः ओम चतुर्मास्योत्तरस्तवारण्याय नमः नमः ओम पूजाय नमः ओम सर्वदेवाय नमः ओम गोविंदाय नमः ओम विजयाय नमः त्रिगुणाय नमः पार्वतीयाय नमः अपवित्राय नमः राधव्याय नमः योगयोगिने नमः आमलाय नमः अमृताय नमः ओम नमः भूलोकाय नमः सुताय नमः रामकृष्णाय पूजाय नमः शिवाय नमः राममणियाय नमः नंदयाय नमः योगिने नमः मुक्ताय नमः योगदुष्टाय नमः पुराणविषयाय नमः ज्ञानदे नमः वैष्णवे नमः शिवसुखदाय नमः नारायणे नमः संदर्याय नमः मूलाधारि पावने नमः अलोकविहाराय नमः श्रीरामध्यानाय नमः रामयाय नमः गोमतीनाय नमः गुरीनगाय नमः आवानवैभावने नमः ज्ञानभोज्ञानाय नमः ओम श्री रामदेवाय नमः शिवाय नमः प्रवेशनाय नमः श्री दुर्गाष्टोत्तरशतनामे नमः श्री महाकालाय नमः श्री महासंस्काराय श्री
కళ్యాణం అవుతుంది. కూర్చుంటే కూర్చోండి. తులసి కళ్యాణం. వేసేసారండి. వేసేసారు. దండలు ఎప్పుడు వేసుకుంటాను? కళ్యాణం అయ్యా. ఇప్పుడు ఏంటంటే వాళ్ళకు అభిషేకం చెప్పారు. అన్ని అక్కడ ఇచ్చేయండి చెప్పి అగరబత్తులు చేసి మీరు కూడా రావాలి కదా. నమస్కారం చేసుకోండి. జీవన సాధ్యం కరుణాదోత్రం మయా గృహం సత్యం ప్రియోజనాన్ని ఆయుమానకాలే మహాదేవే రాత్నాన్ని స్వామి పన్ను పెట్టండి. పన్ను నైవేద్యం పెట్టండి. అన్ని పెట్టకండి. ఎట్లా పండు ఇచ్చేది పండు పొట్టు తీయడం. పండు పొట్టు తీసి నీళ్ళండి మీకు ఇచ్చిన పండు. ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् चक्षुषन्ते विषयामि नमो विष्णुभगवानाय स्वाहा भगवानाय स्वाहा भगवानाय स्वाहा स्वाहा मध्ये मध्ये वाणिज्यकामना विष्णुभ्यामि अस्त्रप्रक्षणवाहितानभ्यामि तुलसीदात्मनानि स्वामिने नमः नमोऽहं निवेदनं दत्म्यामि आङ्गुलम् अकमलपक्षं लक्षत्रवेणि आङ्गुलं योगी विलयश्चकर्पूरे नागवल्ले दले समुद्राय दुर्वक्षणाङ्गुलं दत्म्यामि किलर्पे सर्वेतन् हिरण्यगर्भगुलस्वमेमा विद्वांसु अनन्तात् समय श्रीमन् महागुरुश्री दातनानि स्वामी नमः सुवर्ण विष्णु लक्षणां भक्म्यामि जलं कर्पूर वेलिंचन अमिते कर्पूर ప్రమిదలో 2 కిలోలు ఉంటాయి. ప్రమిదలు వేసినప్పుడు అది తీసుకొని వెలిగించండి. చెప్పండి. ఓం గౌరేభ్యో గౌరేభ్యో గౌరేభ్యాయ దేవేభ్యో గౌరేభ్యో నమః మంగళమాంగళ్యే దేవే సర్వసాధికే శరణ్యే బ్రహ్మహే దేవి నారాయణీ నమోస్తుతే కర్పూర హరికృష్ణారాయ భద్రాధారం దేవాయ నారాయణ హే భగవాన్ శ్రీమన్ నమామి బలో శ్రీ తులసీదాసనారాయణ స్వామి భగవాన్ కీ జై. ఆరతుడు నేను చెప్పి తొంగి కళ్ళగలుగుతాను. बोलो गणेश महाराज की जय. तुलसीदासनारायण स्वामी भगवान की जय. नमः पार्वती पति हर हर महादेव शंभो शंकर. आनंदगर्भस्यामि नमस्करोमि मंत्रपुष्पाञ्जने. ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्. महादेवी च विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मीः प्रचोदयात्. रुद्रप्रतिष्ठाय विद्महे वटवक्षाय धीमहि तन्नो गरुडः प्रचोदयात्. ईशानदिग्भ्यानां ईश्वरस्वभूतानां ब्रह्मादिब्रह्मणोदिब्रह्मा स्वामी अस्मृतानिशं वेदोक्तसुवर्णादिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि. क्लेशनिर्वहति यानि गानि च भागानि जन्मानि कृतानि च तानि तानि विदश्यन्ति. यानि यानि च भागानि जन्मानि कृतानि च तानि तानि निष्ठन्त्यैव लक्ष्मणानि देवदे. आपोहं पावकमाहं पावत्तां वत्सपहात्मायमन्त्र्यादेव शरणाय भवत्सरण्यतां करुणास्ते त्वमेवं शरणं मम. तस्मात् ज्ञानवादिना रक्षरक्षोधे महातुलसीदासनारायण स्वामिने नमः. आत्मावे नमस्कारान् समर्पयामि. नमस्कारं नमोधानं वस्तुजनातं मार्गज्ञानं विक्रमे देवादरगाने सर्वदा अमोघं पुण्डरीकाक्षं प्रविज्ञानं सुतनं. ओम श्रीमन्महाश्री तुलसीदासनारायण स्वामिने नमो नमः. प्रार्थनस्कान्तभ्यामे बलं भगवत्परमया देवस्थानं नमस्व रेणमे गमनाभ्यां सर्वे जन्मजन्महि बलेन मृतं त्रैलोक्यनाथं तस्मात् हत्ये चैतन्यमात्रायामि अक्षन्तरपुष्पं पूजयामि. ఇప్పుడు దాకా అభిషేకం జరిగిందండి. ఇప్పుడు కళ్యాణం జరుగుతుంది.